मित्राणि नमस्कारः। नवमी कक्ष्यायाः मणिका पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं सप्तमपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति तरवे नमोस्तु इति। तरवे इत्यस्य कः अर्थः भवति? तरुः इत्यस्य अर्थः वृक्षः इति भवति। तरु इति उकारान्तपुल्लिङ्गशब्दस्य चतुर्थी विभक्तेः एकवचने तरवे इति रूपं भवति। तरवे अर्थात् वृक्षाय इति भवति। नमोस्तु इत्यस्य कः अर्थः भवति? नमोस्तु इत्यत्र पदद्वयम् अस्ति, नमः तथा अस्तु। नमः इत्यस्य अर्थः प्रणामः इति भवति। अस्तु इत्यस्य अर्थः भवतु इति भवति। अतः तरवे नमोस्तु इत्यस्य अर्थः भवति वृक्षाय प्रणामः भवतु। पश्यन्तु, पाठस्य आरम्भे एकः संवादः दत्तः अस्ति। अस्मिन् संवादे विद्यालये वृक्षारोपण उत्सवस्य विषये चर्चा अस्ति। एतं संवादम् अधुना पठामः। अत्र प्रथमं प्रत्यूषः पृच्छति। अर्णव, त्वम् अद्य कं वृक्षमारोपयितुम् आनीतवान्? मया तु आम्रवृक्षस्य पादपः आनीतः। अहं तु अर्जुनवृक्षस्य पादपम् आनीतवान्। मया तु हरिशृङ्गारः आनीतः। छात्राः, धन्याः ननु यूयं यतु वृक्षान् प्रति एवं समादरभावं धारयथ। आचार्य, एषा भवतामेव प्रेरणा। आचार्यवर, उत्सवे केषां पद्यानां गायनं करणीयम्? मणिका पुस्तके यानि पद्यानि सप्तमे पाठे दत्तानि तेषामेव सस्वरं पाठं करिष्यामः। आम् आम्, पठामः, गायामः, वृक्षान् प्रति कृतज्ञतां च अनुभवामः। अधुना तरवे नमोस्तु इति पाठस्य सुभाषितानि पठामः। सुभाषितम् इत्युक्ते सुन्दरं वचनं, गुड् सेयिङ्ग् इत्यर्थः। अस्मिन् पाठे वृक्षाणां त्यागस्य परोपकाराणां च विषये वर्णनम् अस्ति। वृक्षाः कथं सज्जनानाम् इव व्यवहारं कुर्वन्ति इति विशिष्य अत्र आम्र, निम्ब तथा चन्दनवृक्षाणां गुणानां गानम् अस्ति। अधुना सुभाषितानां गानं कुर्मः। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव। वृक्षाः सत्पुरुषा इव। अहो ईशां वरं जन्म सर्वप्राण्युपजीवनम् धन्या महिरुहायेभ्यो निराशायान्ति नार्थिनः। पत्रपुष्पफलच्छाया
मूलवल्कलदारुभिः गन्धनिर्यास भस्मास्ते तोक्मयि कामान् वितन्वते आम्र यद्यपि गता दिवसास्ते पुष्पसौरभफलप्रचुराये हन्त सम्प्रति तथापि जनानां छाययैव दलयस्यति तापम् मूलं भुजङ्गैः शिखरं प्लवङ्गैः शाखाविहङ्गैः कुसुमानि भृङ्गैः नास्त्येव तच्चन्दनपादपस्य यन्नाश्रितं सत्त्वभरैः समन्तात् यन्नाश्रितं सत्त्वभरैः समन्तात् निम्ब त्वदीयकटुता यदिदाहहन्त्री गायन्तु मूढमनुजास्तव दोषगाथाः तप्तास्त एव तपनोपमपित्ततापैः गास्यन्ति मित्रवर तावकगीतकानि धत्ते भरं कुसुमपत्रफलावलीनां घर्मव्यथां वहति शीतभवामृजं च यो सर्वमर्पयति चान्यसुखस्य हेतोः तस्मै वदान्यगुरवे तरवे नमोऽस्तु तस्मै वदान्यगुरवे तरवे नमोऽस्तु तस्मै वदान्यगुरवे तरवे नमोऽस्तु। इदानीं प्रत्येकं सुभाषितस्य विवरणं पश्यामः। अधुना प्रथमं सुभाषितं पठामः। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षाः सत्पुरुषा इव। अधुना श्लोकस्य पदविभागं कुर्मः। छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयम् आतपे फलानि अपि परार्थाय वृक्षाः सत्पुरुषा इव। अस्य सुभाषितस्य अन्वयं पश्यामः। वृक्षाः छायाम् अन्यस्य कुर्वन्ति। वृक्षाः स्वयम् आतपे तिष्ठन्ति। वृक्षाः फलानि अपि परार्थाय यच्छन्ति। वृक्षाः सत्पुरुषाः इव भवन्ति। एवं सुभाषितस्य 4 वाक्यानि भवितुम् अर्हन्ति। प्रथमं छायाम् अन्यस्य कुर्वन्ति। द्वितीयं स्वयम् आतपे तिष्ठन्ति। तृतीयं फलानि अपि परार्थाय यच्छन्ति। चतुर्थं वाक्यं वृक्षाः सत्पुरुषाः इव भवन्ति। अत्र कुर्वन्ति, तिष्ठन्ति, यच्छन्ति, भवन्ति इति क्रियापदानि सन्ति। प्रथमं वाक्यम् अस्ति छायाम् अन्यस्य कुर्वन्ति। छाया इत्युक्ते छाओ अथवा शाडो। कुर्वन्ति इत्युक्ते करते हैं अथवा डू। द्वितीयं वाक्यम् अस्ति स्वयम् आतपे तिष्ठन्ति। आतपे इत्युक्ते सूर्यस्य प्रकाशे। हिन्द्यां प्रचण्ड धूप में
अर्थात् स्वयं सूर्यस्य तीक्ष्णातपे तिष्ठन्ति। अधुना अग्रिमं वाक्यं पश्यामः। फलानि अपि परार्थाय यच्छन्ति। परार्थाय इत्युक्ते अन्याय, हिन्द्यां दूसरे के लिए। अन्तिमं वाक्यम् अस्ति वृक्षाः सत्पुरुषाः इव भवन्ति। सत्पुरुषाः इत्युक्ते सज्जनाः, इव इत्युक्ते सदृशाः इति। अधुना उत्तराणि वदन्तु। वृक्षाः किं कुर्वन्ति? वृक्षाः छायां कुर्वन्ति। वृक्षाः छायां कस्य कृते कुर्वन्ति? वृक्षाः छायां अन्यस्य कृते कुर्वन्ति। वृक्षाः स्वयं कुत्र तिष्ठन्ति? वृक्षाः स्वयं आतपे तिष्ठन्ति। वृक्षाः फलानि अपि कस्मै यच्छन्ति? वृक्षाः फलानि अपि परार्थाय यच्छन्ति। वृक्षाः कीदृशाः भवन्ति? वृक्षाः सत्पुरुषाः इव भवन्ति। अधुना श्लोकस्य भावार्थं पश्यामः। वृक्षाः मूलतः सज्जनानाम् इव परोपकारिणः सन्ति। वृक्षाः स्वयं ग्रीष्मकालस्य तीक्ष्णे आतपे तिष्ठन्ति, परन्तु अन्येषां कृते छायां यच्छन्ति। ये श्रान्ताः यात्रिणः तत्र आगच्छन्ति ते छायायाम् उपविश्य सुखम् अनुभवन्ति। वृक्षाः स्वफलानि स्वयं न खादन्ति, अपितु एतेषां वृक्षाणां फलानि परेभ्यः एव भवन्ति। अन्ये जनाः एव वृक्षाणां फलानि खादन्ति। अनेन प्रकारेण वृक्षाः स्वयं कष्टे स्थित्वा अन्येभ्यः सुखं यच्छन्ति। अतः एते वृक्षाः परोपकारिणः सज्जनाः एव सन्ति। अधुना हिंदी भावार्थं पश्यामः। वृक्ष दूसरों के लिए तो छाया प्रदान करते हैं, परंतु स्वयं प्रचंड धूप में रहते हैं। उनके तो फल भी दूसरों के लिए ही होते हैं। इस प्रकार वृक्ष वस्तुतः सज्जनों के समान होते हैं। अधुना आंग्लार्थं पश्यामः। The trees provide shadow for others, but stand in the sun themselves. Their fruits are also for others. So, the trees are like noble ones. अधुना द्वितीयं सुभाषितं पठामः। अहो येषां वरं जन्म सर्वप्राण्युपजीवनम् धन्या महीरुहायेभ्यो निराशायान्ति नार्थिनः। अधुना श्लोकस्य पदविभागं पश्यामः। अहो येषां वरं जन्म सर्वप्राणि उपजीवनम् धन्याः महीरुहाः येभ्यः निराशा यान्ति न अर्थिनः। अधुना श्लोकस्य अन्वयं पश्यामः। अहो एते महीरुहाः धन्याः येभ्यः अर्थिनः निराशाः न यान्ति। अतः येषां सर्वप्राणि उपजीवनं जन्म वरम् अस्ति। अस्य श्लोकस्य वाक्यद्वयं भवितुमर्हति। आदौ श्लोकस्य प्रथमं वाक्यं पश्यामः। अहो येषां सर्वप्राण्युपजीवनं जन्मवरम् अस्ति। अहो इति आश्चर्यबोधकं पदम्। येषाम् अर्थात् वृक्षाणाम्। वरम् इत्युक्ते श्रेष्ठम्। हिन्द्यां श्रेष्ठ, आङ्ग्ले बेस्ट् इति।
श्लोके एषाम् इति पदं केषां कृते प्रयुक्तम्? एषाम् इति पदं वृक्षाणां कृते प्रयुक्तम् अस्ति। एषां किं वरम् अस्ति? एषां जन्मवरम् अस्ति। कीदृशं जन्मवरम् अस्ति? सर्वप्राण्युपजीवनं जन्म वरम् अस्ति। सर्वप्राण्युपजीवनम् इत्युक्ते सर्वेषां प्राणिनां जीविकायाः साधनम्। सर्वप्राण्युपजीवनं जन्म इत्यत्र जन्म इति विशेष्यपदम्, सर्वप्राण्युपजीवनम् इति विशेषणपदम् अस्ति। श्लोकस्य द्वितीयं वाक्यम् अस्ति एते महीरुहाः धन्याः येभ्यः अर्थिनः निराशा न यान्ति। एते इत्युक्ते ये अर्थात् वृक्षाः, न यान्ति इत्युक्ते न गच्छन्ति। महीरुहः इत्युक्ते भूमौ उत्पन्नः अथवा वृक्षः। येभ्यः इत्युक्ते जिन्से। अर्थिनः इत्युक्ते अभिलाषिणः अथवा इच्छुकाः। अर्थिन् शब्दस्य प्रथमाविभक्तेः बहुवचने अर्थिनः इति भवति। निराशाः इत्युक्ते येषाम् आशाः निर्गताः सन्ति अथवा निराशां प्रति। अधुना उत्तराणि वदन्तु। धन्याः के? धन्याः महीरुहाः। कीदृशाः अर्थिनः? निराशाः अर्थिनः। के न यान्ति? अर्थिनः न यान्ति। अधुना श्लोकस्य भावार्थं पश्यामः। वृक्षाणां जन्म श्रेष्ठं मन्यते, यतः एतेषां जन्म सर्वेषां जीवानाम् उपकाराय भवति। एते वृक्षाः धन्याः येषां समीपे आगत्य अर्थिनः निराशां न प्राप्नुवन्ति। वृक्षाः तेभ्यः फलानि, पुष्पाणि, छायां च यच्छन्ति। अधुना श्लोकस्य हिन्द्यर्थं पश्यामः। वृक्षों का जन्म सभी प्राणियों के लिए उपकारक है, क्योंकि फल, फूल व छाया के अभिलाषी लोग इनके पास आकर निराश नहीं होते, अतः इनका जन्म धन्य एवं श्रेष्ठ है। अधुना आंग्लार्थं पश्यामः। The life of trees is salutary, which supports all other living beings. All the beings which approach the trees with any desire do not return dejected, and hence the trees are blessed. वृक्षस्य प्रत्येकः अङ्गः मानवाय उपयुक्तः इत्यस्मिन् विषये अग्रिमं सुभाषितम् अस्ति। पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्ति तोक्मैः कामान् वितन्वते। अस्य सुभाषितस्य पदानि विभज्य पश्यामः। पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यास भस्म अस्थि तोक्मैः कामान् वितन्वते। इदानीम् अन्वयं पश्यामः। वृक्षाः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्थितोक्मैः च अस्माकं सर्वान् कामान् वितन्वते। अस्य सुभाषितस्य एकं वाक्यं भवितुम् अर्हति। वृक्षाः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः
गन्धनिर्यास भस्मास्थितोक्मैः च अस्माकं सर्वान् कामान् वितन्वते। अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदं वितन्वते इति अस्ति। वितन्वते इत्युक्ते प्रसारयन्ति। कामान् इत्युक्ते कामनाः अथवा इच्छाः इति भवति। मूलम् इत्युक्ते जडम्। वल्कलम् इत्युक्ते छाल् इति हिन्द्याम्। दारु इत्युक्ते काष्ठम् अथवा लकड़ी। निर्यासः इत्युक्ते हिन्द्याम् गोन्द्। गम् इति आङ्ग्ले। अस्थि इत्युक्ते हिन्द्याम् हड्डी, आङ्ग्ले च बोन्। तोक्म इत्युक्ते चर्म, हिन्द्याम् खाल्, आङ्ग्ले बार्स् इति। के वितन्वते? वृक्षाः वितन्वते। वृक्षाः कान् वितन्वते? वृक्षाः कामान् वितन्वते। वृक्षाः कैः कामान् वितन्वते? वृक्षाः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः कामान् वितन्वते। इतोपि कैः कामान् वितन्वते? गन्धनिर्यास भस्मास्थितोक्मैः च अस्माकं सर्वान् कामान् वितन्वते। अत्र श्लोकस्य भावार्थः अस्ति वृक्षाः स्वपत्रेण, पुष्पेण, फलेन, छायया, मूलेन, वल्कलेन, दारुणा च अस्माकं सर्वान् कामान् विस्तारयन्ति। तथैव गन्धेन, निर्यासेन, भस्मना, अस्थिना, तोक्मना च वृक्षाः अस्माकं सर्वान् कामान् पूरयन्ति। अधुना श्लोकस्य हिन्द्यर्थं पश्यामः। वृक्ष अपने पत्तों से, फूलों से, फलों से, छाया से, जड़ से, छाल से तथा लकड़ी से हम सबकी कामना पूरी करते हैं। ये वृक्ष अपनी गंध से, अपने रस से, लकड़ी के रूपों में जलने के बाद राख, काष्ठ रूपी अस्थि तथा अपनी छाल रूपी त्वचा के द्वारा हमारी मनोकामना पूरी करते हैं। अधुना आंग्लार्थं पश्यामः। The trees fulfill the wants of living beings by providing the leaves, flowers, fruits, shadow, roots, barks, wood, and also by odor, gum, ashes, and bones, and the shoots. अधुना चतुर्थं सुभाषितं पठामः। आम्र यद्यपि गता दिवसास्ते पुष्पसौरभ फलप्रचुराये हन्त सम्प्रति तथापि जनानां छाययैव दलयस्यति तापम्। अस्य सुभाषितस्य पदानि विभज्य पश्यामः। आम्रा यदि अपि गता दिवसाः ते पुष्पसौरभ फलप्रचुराः ये हन्त सम्प्रति तथा अपि जनानां छायया एव दलयसि अतितापम्। अधुना अस्य सुभाषितस्य अन्वयं पश्यामः। हे आम्रा, यद्यपि ते पुष्पसौरभफलप्रचुराः ये दिवसाः गताः तथापि त्वं सम्प्रति जनानां छायया एव अतितापं दलयसि। पश्यन्तु, अस्य सुभाषितस्य वाक्यं लिखामः। प्रथमं वाक्यम् अस्ति हे आम्रा, यद्यपि ते पुष्पसौरभफलप्रचुराः
ये दिवसाः गताः। अत्र हे आम्र इति आम्रवृक्षस्य कृते सम्बोधनं पदम् अस्ति। यद्यपि इत्युक्ते हिन्द्यां वैसे तो, आङ्ग्ले च आल्थो इति। ते इत्युक्ते तव, प्रचुराः अर्थात् आधिक्यम् अथवा अधिकता। ये दिवसाः इत्युक्ते जो दिन, गताः इत्युक्ते अतीताः। पुष्पसौरभफलप्रचुराः ये दिवसाः इत्यत्र पुष्पसौरभफलप्रचुराः इति विशेषणपदम् अस्ति। दिवसाः इति विशेष्यपदम् अस्ति। द्वितीयं वाक्यं पश्यन्तु। हन्त तथापि सम्प्रति जनानां छायया एव अतितापं दलयसि। अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदं दलयसि इति। हन्त इति हर्षबोधकम् अव्ययपदम्। सम्प्रति इत्यपि अव्ययम्। अस्य अर्थः भवति अधुना इति। तथापि इत्यत्र पदद्वयम् अस्ति। तथा अपि इति। एतत् संयोजकपदं भवति। यद्यपि इत्यस्य सम्बन्धं द्योतयितुं तथापि इत्यस्य अव्ययस्य प्रयोगः क्रियते। दलयसि इत्युक्ते दूरीकरोषि अथवा नाशयसि। अधुना प्रश्नोत्तराणि पश्यामः। किं दलयसि? अतितापं दलयसि। कया अतितापं दलयसि? छायया अतितापं दलयसि। केषाम् अतितापं दलयसि? जनानाम् अतितापं दलयसि। अधुना श्लोकस्य भावार्थं पश्यामः। हे आम्र, यद्यपि ते दिवसाः अतीताः, येषु दिवसेषु त्वयि पुष्पाणि सुगन्धः फलानि च प्रचुरमात्रया भवन्ति स्म, तथापि त्वम् अधुना जनानां छायाद्वारा एव तीक्ष्णं तापं दूरीकरोषि। सुभाषितस्य हिन्द्यां भावार्थः। हे आम के पेड़, तुम्हारे वे दिन चले गए जिन दिनों तुझ में सुगंधित फूल खिलते थे, स्वादिष्ट फल आते थे, तथापि आज तुम अपनी छाया से ही लोगों के तापों को दूर करते हो। अधुना आंग्लार्थं पश्यामः। O mango tree, those days are over during which you were full of fragrant flowers and sweet fruits. But now, after providing plenty of fruits, you remove the grievance due to the fiery temperature of the people with your shadow. मित्राणि, एतावता वयं सप्तमपाठस्य प्रथमं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।